शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये गुरवे सर्वलोकानां विषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। जन्माद्यस्य यतोऽन्वयातितरतच्चार्तेष्वभिघ्नस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्सूरयः तेजो वारिमृदां यदा विनिमयो यत्र सर्गो मृषा दाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि धर्मप्रौञ्चितकैतवोऽत्र परमो निर्मत्सराणां सदा वेद्यं वास्तवमत्र वस्तु शिवदं तापत्रयोन्मूलनम् श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यते प्रकृतिभिः शुश्रूषभिक्षक्षणात् निगमकल्पतरोर्गलितं फलं शुकमुखातमृतद्रवसंयुधं पिबत भागवतं रसमालयं मुहुरघोरसिका भुवि वावुकाः नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयन् यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरककातर आजुगाव पुत्रेदि तन्मयतया तरवोऽभिनेदु तं सर्वभूतहृदयं मुनिमानतोऽस्मि यस्वानुभावमखिलत्रि श्रुतिसारमेघमध्यात्मकं तपति तीर्षदां तमोदं संसारिणां करुणयाः पुराणगुह्यं तं व्याससूनुमुपयामि गुरुमुनीनां मूगं करोति वाचालं पङ्कुं लङ्घयते गिरिं यत्कृपातमकं वन्दे परमानन्दमाधवं यं ब्रह्मा वरुणेन्द्ररुद्रमरुतस्तन्वन्दिति दिव्यस्तव वेदै साङ्गपदक्रमोपनिषदैर्गायन्ति यं सामगाः ध्यानावस्थितगद्गदेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुसुर असुरगणा देवाय तस्मै नमः कोमलं कूजयन् वेणुं श्यामलोऽयं कुमारकः वेदवेद्यं परं ब्रह्म भासदां पुरदो मम भूतैर्महद्भिर्य इमा पुरो विभो निर्माय शेते शतमूषु पूरुषः भुङ्क्ते गुणः षोडश षोडशात्मकः सोऽलङ्कृशिष्टभज भगवान् भजांसि मे सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रय विनाशाय श्रीकृष्णाय वयं नुमः अथ सप्तदशोऽध्यायः श्रीशुकोवाच तत्र भगवतः साक्षात् अञ्जलिङ्गस्य विष्णुर्विक्रमदो वामपादाङ्गुष्ठनखनिर्भिन्नोर्ध्वाण्ड कडाः विवरेणान्तः प्रविष्टाया बाह्यजलधारा तच्चरणपङ्कज वनेन नेजरारुण किञ्जकल्कोपरिञ्जिता विल जगदकमलाक पकोसस्पर्शमलामला साक्षात् भगवत्पदीन्यत्तु तेनुपलक्षितवजोभिधीयमानादिमहदा कालेन सहस्रोपलक्षणेन दिवो मूर्धन्यवततार यत्तद्विष्णु पदमाहुः यत्र कभाववीरव्रत औतानपादिः परमभागवतो स्मृत्कुरदेवता चरणारविन्दोद इति यामुनः सवनमुत्कृष्यमाण भगवद्भक्तियोगेन दृढं क्लिद्यमानान्तर्हृदय औत्कण्ठ्यविवशा मीलित लोचनयुगलकुट्मलविगलिताम्बबाष्फल कस्याभिव्यज्यमानरो पुलगकुलगोधुबानि परमादरेण शिरसा बिभर्ति तद सप्त ऋषयस्तत्प्रभावाञ्जि न्यायां ननु तपस आद्यन्तीः सिद्धिरेतावती भगवती सर्वात्मनि वासुदेवेनु परद भक्तियोगलाभेनैवोपेक्षितानार्थमागतयो मुक्तिमिवागदा मुमुक्षव इव सबहुमानमद्याभि जडाजूडैरुद्वहन्ति तदोनेकसहस्रकोटिविमानानीक सङ्कुल देवयानेनावतरन्तीन्दु मण्डलमावार्य ब्रह्मसदने निपतति तत्र चतुर्धा भिद्यमान चतुर्भिन्नाम् अभिश्चतुर्दिशाम् अभिस्पन्दति नदन नदनदीपति मेवाभिनिविशवति सीताळनन्दका चक्षुर्भद्रेति सीता तु ब्रह्मसदनात् केसराचलनादि गिरिशिखरेभ्योऽधोद प्रस्रवति गन्धमादनमूर्धसु पतित्वान्तरेण भद्राश्ववर्षं प्राच्यां दिशि क्षारसमुद्रमभिप्रवशति एवं माल्यवच्चिकरणानि पतन्ति तदोनु परदवेगाक्रतुमालम् अविचक्षुप्रतीच्यां दिशि सरितपतिं प्रविशति
भद्राचोतरतो मेरुशिरसो निपतिता गिरिशिखाराद् निरिशिखिरमधिताय शृङ्गपद शृङ्गादवस्यन्दमान उत्तरास्तु कुरून्वभिद उदीच्यां दिशि जलधिमभि प्रविशति तदैवाळनन्दा दक्षिणेन ब्रह्मसदनात् बहूनि गिरिकूडान्यतिक्रम्य हेमकूडादयम् अकूडान्यदिरभसदरसङ्किसा लुटयन्ती भारतमपि वर्षं दक्षिणस्यां दिशि जलधिमभि प्रविशति यस्यां स्नानार्थं चागच्छतः पुंस पदे पदेष्वमेधराजसूयादीनां फलं न दुर्लभम् इति अन्ये च नदा नद्यस्त वर्षे वर्षे सन्ति बहुशो मेर्वादि गिरिदुहितर शतशः तत्रापि भारतमेव वर्षं कर्मक्षेत्रमन्यान्यष्टवर्षाणि स्वर्गिणां पुण्यशेषोपभोगस्थानानि बहुमानि स्वर्गपदानि व्यपदिशन्ति येषु पुरुषाणामुयुधपुरुषायुर्वर्षाणां देवकल्पानां नागायुधप्रणानां वज्रसंहनबलवयोमाद प्रमुदितमहासौरदमिथुन व्यवायापवर्गवर्षधृतैर्गर्भ कळत्राणां तत्र तु तेद्रायुगसमकलो वर्तते यत्र देवपतयः स्वै स्वै गणनायकैर्विहितं महार्हणा सर्वतु कुसुमसद्भगफलगि सलय श्रिया नम्यामान बिडफलदा बिडपिबिरुपि शुम्भ मानचूर्णाकाननश्रमायातन वर्षनिरिद्रोणीषु तदा चामलजलायशेषु विकच विविध नव नवनवरुहा मोदमुदित राजहंस जलकुक्कुडकारन्दवासर चक्रवादागि बिर्मद्दुरु दुकर निकराकृति विरूप कूजितेषु जलक्रीडादिभिर्विचित्रविनोदैः सुललित सुरसुन्दरीणां कामकलिलविलासहासलीलावलोकाकृष्टम् अनोदृष्टयः स्वैरं विहरन्ति नवस्वभि वर्षेषु भगवन्नारायणो महापुरुषः पुरुषाणां तदनुग्राहायात्मतत्त्वव्यूहेनात्मनाद्याभिः सन्निधीयते इळावृते तु भगवान् भव एक एव पुम्मान ह्यन्यस्तत्रोपरो निर्विशदि भवान्य शापनिमित्तज्ञो यल्प्रवेक्ष्यद स्त्रीभावस्तल्पश्चाद्वक्ष्यामि भावानीनादै स्त्रीगणाबुधसहस्रैरवरुमानो भगवदच्चतुर्मुक्तेर्महापुरुषस्य तुरीयां तामसीं मूर्तिं प्रकृतिदात्मनः सङ्घर्षणसंज्ञातमात्मसमाधिरूपेण सन्निधप्यैतदभिगृह्णन् भव उपधावति श्रीभगवानुवाच ओं नमो भगवते महापुरुषाय सर्वगुणसंज्ञा नायानन्दाय व्यक्ताय इति नम इति भजे भजन्यारणपादपङ्कजं भगस्य कृष्णस्य परं परायणं भक्तेष्वलम्भाविदभूतभावनं भवापहं त्वा भवभावमीश्वरं न यस्य माया गुणचित्तवृत्तिभिर्निरीक्षतो हृण्वपि दृष्टिरज्यते ईशे यदा नोजितमन्युरं हसां कस्तं न मन्येद जिगीषुरात्मनः असदृशो यः प्रतिभाति मायया शिवेव मध्वासवताम्रलोचनः न नागवद्वोर्हण ईशिरे ह्रिया यत्पादयो स्पर्शनदर्शितेन्द्रियाकां यमाहुरस्य स्थितिजन्म संशयं त्रिभिर्विहीनं यमनन्दमृषयः न वेदसिद्धार्थमिव क्वचित् स्थिरम् भूमण्डलं मूर्धसहस्रधामसु यस्याद्य आसीत् गुणविग्रहो महान् विज्ञानधिष्णु भगवान् चक्र यत्सम्भवोकं त्रिवृदात्वस्वतेजसा वैकारिकं तामसमैन्द्रियं सृजेत् एदेवयं यस्य वशे महात्मनः स्थिता शकुन्दा इव सूत्रयन्त्रिताः महानकं वै कृततामसेन्द्रियाः सृजाम सर्वे यदनुग्रहादिदं यन्निर्मितां कर्ह्यजि कर्मपर्वणि मायां जनोऽयं गुणसर्गमोहितः न वेदनिस्तारणयोगमञ्जसा तस्मै नमस्ते विलयोदयात्मने इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पञ्चमस्कन्धे सप्तदशोऽध्यायः। थैंक यू।